पश्यन्तु मित्राणि, श्री सदाशिवपरिसरे शिक्षासौधे अत्र विभागाध्यक्षमहोदयाः उपविशन्ति एवं पश्यन्तु अत्र स्मार्ट क्लासरूम नाम अभिशोभितकक्षाः अस्ति एवं अत्र कंप्यूटर लैब नाम सङ्गणकप्रकोष्ठः बहूनि सङ्गणकानि सन्ति अत्र। अहं सङ्गणकेन किञ्चित् कार्यं करोमि, पश्यन्तु सर्वे कुर्वन्ति, मम मित्राणि सन्ति सर्वे कुर्वन्ति। अरे झिलि किं चलति रे? इदानीं सङ्गणके जगन्नाथ स्वामिनयनपथगामी इति नामं लिखामि। ओ एवं वा? तर्हि मम नाममपि अस्ति सूर्यनारायणाचार्य। सर्वे सन्ति। भो भ्रातः किं चलति भो? इदानीं सङ्गणकमध्ये कार्यं करोमि भो। ओहो, कार्यं करोति, अस्तु। अरे मुकेश किम् अन्वेषणं? ओ आ इति लिखामि। ओ आ इति, अस्तु अस्तु। भवान्? अरे सङ्गणकस्य अभ्यासः। अस्तु, अभ्यासं करोति। पश्यन्तु सर्वे। सर्वे किञ्चित् लिखन्ति। अरे सौम्य आं वदतु। किं सूचना सम्प्रेषणं आमां लिखिष्यति? अस्तु अस्तु अस्तु। सङ्गणकेन कार्यं करोति चेत् अहं पृच्छामि, अत्र किं स्थापयन्ति? अत्र पेन् ड्रैव् स्थापयितुं शक्यते। ओहो सम्यक्, परन्तु पेन् ड्रैव् न, तर्हि स्मृतिशलाका। किं? स्मृतिशलाका। आम्। एतत् किम्? एतत् सङ्गणकं। सङ्गणकं, कंप्यूटर् न। आम्। एतत् किं? स्मृतिशलाका। पेन् ड्रैव् न। पेन् ड्रैव् न। कंप्यूटर् नाम सङ्गणकं, पेन् ड्रैव् नाम स्मृतिशलाका। अस्तु, पुनर्मिलामः। भवन्तः सर्वे सङ्गणकेन कार्यं कुर्वन्तु। पुनर्मिलामः।